ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ओम नमो भगवते वासुदेवाय नमः। ओम विश्वं विष्णु वशत्कारो भूत भव्य भवत् प्रभु भूतकृत भूतभृत भावो भूतमा भूत भावनः भूतात्मा परमात्मा च मुक्तानां परमं गतिः अव्ययः पुरुष साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्व शिवः स्थाणो भूतादिः निधिः अव्ययः संभवो भावनो भर्ता प्रभवः प्रभु ईश्वरः स्वयंभू शंभु आदित्या पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषिकेशः पद्मनाभो अमरप्रभु विश्वकर्मा मनुस्त्वष्टास्तविष्टास्तवीरो ध्रुवः आग्रहा शाश्वतः कृष्णो लोहिताक्षा प्रतर्दनः प्रभूतात्रिककुबधाम पवित्रमङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिः आत्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिः अच्युतः वृषाकप्यमेयात्मा सर्वयोगिविनिश्चितः वसुः वसुमनाः सत्यः समात्मा संवितः समः अमोघः पुण्डरीकाक्षो विश्वकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रु विश्वयोनि शुचिस्रवः अमृतः शाश्वतः स्थाणुः वरारोहो महातपाः सर्वगः सर्वविद्भानुः विश्वकः सेनुजनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहा चतुर्द्रष्टं चतुर्भुजः भ्राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिः ऊर्जिता अतीन्द्रा संग्रहा सर्गो धृतात्मा नियमो यमः वेदो वैद्यः सदा योगी वीरः माधवो प्रमधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिः महावीर्यो महाशक्तिः महाद्युतिः अनिर्देश्यः वपु श्रीमान् मे आत्मा महाद्रिकः महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविन्दाम्पतिः मरीचिः दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सनधाता सन्धिमान् स्थिरः अजोदुमूर्षणः शास्ता विश्रुतात्मा सुरारिरः गुरु गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो अनिमिषः स्रग्विवाचस्पति उदारधीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रः मूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृतात्मा संवृतः संप्रमर्दनः अहं संवर्तको वह्नि अनिलो धरणीधरः सुप्रसादा प्रसन्नात्मा विश्वधिक विश्वविभुः सत्कर्ता सकृत् साधु जहु नारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्टाशिष्टकृत् शुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदा सिद्धसाधनः वृषाही वृषभो विष्णु वृषपर्वा विशोदरः वर्धनो वर्धमानश्च विविक्तिः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपः सिपिविष्टा प्रकाशनः
ओजः तेजो जितुधरः प्रकाशात्मा प्रतापनः रिद्धः स्पष्टाक्षरो मन्त्रः चन्द्रासु भास्करः द्युतिः अमृतांशोद्भवो भानु सस्रिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमः भूतभव्य भवत्नाथा पवना पावनो अनलः कामः कामकृत्कान्तः कामं कामप्रदः प्रभुः युगादिकृत युगावर्तो नैकमायो महासनः दृश्यो व्यक्तरूपस्य सहस्रजित अनन्तजित इष्टो विशिष्टः शिष्टेटः शिखण्डीनः सोऽवृषः क्रोधः क्रोधकृतकर्ता विश्वबाहु महीधरः अच्युत प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिर्धिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वारदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः अशोकः तारणः तारः शूरः शौरिजनेश्वरः अनुकूलः सतावर्तः पद्यनिभेक्षणः पद्यनाभो अरविन्दाक्षः पद्यगर्भः शरीरवृतः महर्दिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सर्वो भीमा समयज्ञो हविर्हरि सर्वलक्षण्यो लक्ष्मीवान् समिति जयः विक्षरो रोहितो मार्गो हेतुः दामोदरः सः महीधरो महाभागो वेगवानामितासनः उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्नादो ध्रुवः परर्वद्दि परं स्पष्टा तुष्टः पुष्टः सुभीक्षणः रामो विरामो विरजो मार्गो नेयो नयो अनयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः काला परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारास्थावरास्थाणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधना निर्विन्नः स्थविन्नो अभूर्धर्म यूपो महामखः नक्षत्रनेमि नक्षत्री शमा श्यामा शमीहना यज्ञैज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुगधा सुखदा सुहृता मनोहरो जितक्रोधी वीरबाहुर्विदारणा स्वापनः स्वयसो व्यापी नैकात्मा नैकर्मकृता वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्त धर्मकृत धर्मी सदसक्षरम अक्षरम अभिज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्तिनेमि सत्वस्था सिंहो भूत महेश्वर आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूत भुग्धोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो अमृतपः सोमः पुरुजितः पुरुषोत्तमः विनियोजयः सत्यसन्धो दासारः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमित विक्रमः अम्भो निधिरन्नात्मतात्मा महोदधिशयोः अन्तकः अजो महार्हः स्वाभाव्यो जितामृत्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्माति विक्रमः महर्षि कपिलाचार्यः कृतज्ञो मोदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महासिंहाकृतान्तकृत महावराहो गोविन्दा सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधाः स्वाङ्गोजितः कृष्णो दृढः संकर्षणो अच्युतः वरुणो वारुणो वृक्षा पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधा आदित्यो ज्योतिरादित्यः सहिष्णुगतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिविः स्फिका सर्वदृग्व्यासो वाचस्पति अयोनिजः त्रिसामा सामगः सामनिर्वाणभेषजम्भिषकः सन्न्यासकृतक्षमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदा कुवलेशयः गौहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वर्ती निर्वृत्तात्मा संक्षेप्ता क्षेमकृतशिवः श्रीवत्सवक्षा श्रीवासः श्रीपति श्रीमतांबरः श्रीदः श्रीसः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गः सतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन् संशयः उद्दीर्णः सर्वतः चक्षुर्निशा शाश्वती स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो अपृतरथः प्रद्युम्नो अमितविक्रमः
कालनेमिनिः वीरः सौरिसूर्जनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरि कामदेवः कामपालः कामिः कान्ता कृतागमः निर्देश्य वपुर्विष्णुः वीरो अनन्तो धनञ्जयः ब्रह्मणीयो ब्रह्मकृत ब्रह्मा ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मण प्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तभ्यः स्तव प्रियः स्तोत्रं स्तुतिस्तोतारण प्रियः पूर्णः पूरयिता पुण्या पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुमना हवि सद्गतिः सकृतिः सत्ता सद्भूति सत्परायणः सूरसेनो यदुश्रेष्ठा सन्निवासः सुयामुनः भूतावासो वासुदेवा सर्वासुनलयो अनलयानलः दर्पः दर्पदो दुर्दृप्तो दुर्धरो अथा पराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्ति अमूर्तिमान् अनेकमूर्तिरव्यक्त सतमूर्ति सताननः एकोनैकः सवः कः किं यत्तत्पद्यनुत्तमं लोकबन्धु लोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णो हेमांगो वरांगा चंदनांगदी वीरः विषमः शून्यो घृतासीरचलश्चलः अमानी मानदो मान्यो लोक स्वामी त्रिलोकद्रिक सुमेधा मेधजो धन्या सत्यमेधाधराधरः तेजो वृषोदित धरा सर्वशस्त्रभितांबरा प्रग्रहो निग्रहो व्यग्रो नैक सिंहो गदाग्रजः चतुर्मूर्ति चतुर्बाहुश्चतुर्व्यूह चतुर्गति चतुरात्मा चतुर्भावा चतुर्वेद विदेकपात समावर्तो निर्वृतात्मा दुर्जयो दुरत्रिकमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंगः सुतंतुस्तं तु वर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवा सुंदरः सुंदोरत्नाभा सुलोचनार्को वाजसना श्रृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुर्शोभ्याः सर्ववागीश्वरेश्वरः महार्दो महागर्तो महाभूतो महानिधः कुमुदः कुन्दरः कुन्दा पर्जन्यः पावनो अनिलः अमृतांशो अमृतवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिक्ष शत्रुतापनः न्याग्रोधो दुम्बरो अश्वत्थः चाणूरान्ध्रनिसूदनः सहस्रार्चिः सप्तजिह्वा सप्तैधा सप्तवाहनः मूर्तिरनघो अचिन्त्यो भयकृतभयनाशनः अणुबृहत् कृशास्तूलो गुणभृन्नुर्गुणो महान् आदृता स्वदृता स्वास्यः प्रागवंशो वंशवर्धनः भारभृत् कथितो योगी योगी सा सर्वकामदः आश्रमः श्रमणः श्यामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः पराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्य सत्य धर्मपरायणः अभिप्राया प्रियार्हो अर्ह प्रियकृत प्रीतिवर्धना विहार सगतिर्ज्योति सुरुचिर्हतु भुग विभूरविर्विरोचनः सूर्य सवितारविलोचनः अनन्तो हुत भुग्भोक्ता सुखदो नैकजो अग्रजः निर्विष्णु सदामर्षि लोकधिष्ठानम् अद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्रे विक्रम्य यूर्जित शासनः सता शब्दातिकः शब्दसः शिशिरः सर्वरीकरः क्रूरः पेशलो दक्षो दक्षिणा शमिणावरः विद्वत्म वीतभय पुण्यश्रवण कीर्तनः उतारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशना वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीजितमन्युः भयापः चतुर्स्रो गंभीरात्मा विदिशो व्याधिशो दिशः अनादिभूर्भवो लक्ष्मीसुवीरो रुचिरांगदः जननो जनजन्मादि भीमो भीम पराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वः तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भवः स्वस्तरुस्तारः सविता प्रपितामह यज्ञो यज्ञपत्तिर्यज्वा यगांगो यज्ञवाहनः यज्ञभृत् यज्ञकृत यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत यज्ञगुह्यमन्मन्नादेव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नन्दन स्रष्टा क्षितीशः पापनाशनः
शङ्खवृन्नदकी चक्री सार्गरन्धन्वा गधा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधाः सर्वप्रहरणायुधः ॐ नमः इति वनमाली गदी साङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णु वासुदेवो अभिरक्षतु वासुदेवो अभिरक्षतु।